ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सह सीतं न्यवेशयत्। वसिष्ठो वामदेवश्च जाबालीरथकाश्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा अभ्यसिञ्चन्न रव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राख्यं वसवो वासवं यथा। ऋत्विग्भिः ब्राह्मणैः पूर्वं कन्याभिः मन्त्रिभिस्तथा योधैश्चैवाभ्यसिञ्चंस्ते सम्प्रहृष्टासनैगमैः सर्वौषधिरसैर्दिव्यैः दैवतैर्नभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः। छत्रं तु तस्य जग्राह शत्रुघ्नः पाण्डुरं शुभं श्वेतं च वालव्यजनं सुग्रीवो वानरेश्वरः अपरं चन्द्रसङ्कासं राक्षसेन्द्रो विभीषणः मालां ज्वलन्तीं